अर्थानाम् उपक्रमे यं नत्वा कृतकृत्या स्युः तन्नमामि गजाननम्। वीणाधरे विपुलमङ्गलदानशीले भक्तार्तिनाशिनि विरिञ्चि हरीशवन्द्ये कीर्तिप्रदेखिलमनोरथदे महार्हे विद्याप्रदायिनि सरस्वति नौमि नित्यम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरं वन्दे संस्कृतमातरम्। जाह्नवी शिबिरे वयं सर्वे उपविष्टाः। तृतीयपर्याये अहमत्र अस्मि। अद्य चतुर्दशविद्याः इति विषये वदतु इति बोधितः अहम्। वस्तुतः विद्या इत्युक्तौ एका एव, सा विद्या या विमुक्तये। अग्रे गत्वा द्वे विद्ये वेदितव्ये, परा चैव परा च इत्यपि भवति। पुनः अग्रे विद्याश्चतस्रेवैताः लोकसंस्थितिहेतवः, तत्र आन्वीक्षिकी त्रयी वार्ता दण्डनीतिः एवं चतस्रः विद्याः। गच्छता कालेन समग्रस्य धर्मस्य सम्पूर्णस्य तत्त्वस्य बोधाय इतोपि विद्याः आवश्यकाः इति महर्षयः चतुर्दशविद्यानाम् अध्ययनम् आदिष्टवन्तः। चतुर्दशविद्यानाम् अध्ययनं नूतनमस्ति इति न। अत्र ये रघुवंशं जानन्ति अथवा पठितवन्तः ते तां कथामपि जानन्ति। पञ्चमे स्कन्धे पञ्चमे सर्गे तस्य आरम्भः तमध्वरे विश्वजितिक्षितीशं निःशेषविश्राणितकोशजातम् उपात्तविद्यः गुरुदक्षिणार्थी कौत्सः प्रपेदे भरतं तु शिष्यः इति। तत्र यतो हि सः गुरोः सकाशात् चतुर्दशविद्याः पठितवान् इति कृत्वा एकैकस्याः विद्यायाः ऋणमोचनार्थं कोटिसुवर्णमुद्रां प्रयच्छ इति गुरुभिः आदिष्टः। 14 कोटिसुवर्णमुद्रा प्राप्तये रघुसमीपं गच्छति एवं कथा तत्र प्रसङ्गः। अस्तु, अन्ततो गत्वा धनाधिपः कुबेरः रघोः कोषागारं पूरयति। 14 कोटिसुवर्णमुद्रात्मकं धनं सः शिष्यः गुरवे समर्पयति। एतावता प्राचीने भारते विद्या अभ्यासार्थं संरक्षणार्थं इदानीं वयं वदामः किं किं तत्र डोनेशन् न रिसर्च संशोधनार्थं वस्तुतः विद्यासु संशोधनम् इति कश्चन नूतनः आयामः। किञ्च अस्तु, एतावत् पर्याप्तं धनं भवति स्म,
इति अस्माभिः ज्ञायते। अस्मिन् विषये यदि अधिकं ज्ञातुम् इच्छन्ति तर्हि मधुसूदनसरस्वती स्वामिनः प्रस्थानभेदः इति नाम्ना एकं लघुनिबन्धं लिखितवन्तः। ततः एषः विषयः विपुलतया ज्ञातुं शक्यते। पुनश्च बहुषु स्मृतिग्रन्थेषु अपि ज्येष्ठपण्डिताः तद्विषयान् लेखान् लिखितवन्तः, ततः अपि ज्ञातुं शक्यते। प्रायः 10-15 वर्षेभ्यः पूर्वम् अस्माकमेव कश्चन ज्येष्ठकार्यकर्ता गूगल् मध्ये कार्यं करोति स्म, विश्वासः वासुकिः इति। तस्य अनुरोधेन तस्मिन् पर्याये कैलिफोर्निया प्रान्ते प्रस्थानभेद आधारेण अस्य विषयस्य चिन्तनमासीत्। प्रायः तेन तत्सर्वं सुरक्षितमिति अहं मन्ये। अस्तु, तर्हि इदानीं 14 विद्याः काः इत्युक्तौ पुराण न्याय मीमांसा धर्मशास्त्र अंगमिश्रिताः वेदाः स्थानानि विद्यानां धर्मस्य च 14 इति 14 विद्या नामनिर्देशात्मकः एषः प्रामाणिकश्लोकः, आधारभूतश्लोकः। अत्र ग्रन्थानां गणनं नास्ति, विद्यानां गणनमस्ति। तत्र प्रथमं पुराणमिति। वयं जानीमः 18 महापुराणानि सन्ति, 18 उपपुराणानि सन्ति, बहूनि क्षेत्रपुराणानि लघुपुराणानि सन्ति। सर्वमाहत्य एका विद्या, धर्मस्य निर्णयार्थं तत्त्वस्य बोधार्थं सा एका विद्या उपयुक्ता भवति। प्रातः परिषद् विषये किञ्चित् विचारः आसीत्। तत्र परिषद् स्वरूपे अपि पुराणवेत्ता एकः भवेत् इति शास्त्रकाराः वदन्ति। तदनन्तरं न्याय इति द्वितीया विद्या। तत्र न्यायपदेन प्रायः 4 शास्त्राणि संगृहीतानि भवन्ति इति पंडिताः वदन्ति। न्यायवैशेषिकं द्वयं समानमिति वयं जानीमः। कणादन्यायमतयोः बालव्युत्पत्तिसिद्धये इति स्पष्टतया अस्ति एव अन्नम्भट्टस्य वाक्यं। किञ्च तथापि कणादस्य, गौतमस्य, पतञ्जलेः, कपिलस्य च नाम सांख्यं, योगः, वैशेषिकं, न्यायः, इमानि 4 शास्त्राणि न्याय इति पदेन ग्राह्यानि इति वदन्ति। यत्र 4 विद्याः तत्रापि आन्वीक्षिकी अत्यन्तं प्रधाना इति वदन्ति। तत्र आन्वीक्षिकी स्वरूपकथने महर्षिः वात्स्यायनः अपि इमाः विद्याः तत्र ग्राह्याः इति वदति। नाम योगः, सांख्यं, न्यायः, वैशेषिकम्। तदनन्तरं तृतीया विद्या अस्ति मीमांसा। मीमांसा इति पदेन महर्षेः जैमिनेः 12अध्यायी, यत्र प्रवृत्तिमार्गस्य पूर्ववेदभागस्य विचारः भवति। तदनु उत्तरमीमांसा इति, यत्र भगवत्पूज्यपादाः शङ्कराचार्याः तथैव अन्य आचार्याः अपि
निवृत्तिमार्गस्य बोधकानि यानि वेदान्तवचनानि नाम उपनिषद्वाक्यानि तेषां विचारं कुर्वन्ति। मीमांसाद्वयम् आहत्य एका विद्या। पुराण न्याय मीमांसा अनन्तरं वदन्ति धर्मशास्त्रं। धर्मशास्त्रं तु वै स्मृतिः। श्रुतिः इत्युक्तौ वेदः। वेदं सम्यक् अवगत्य वेद प्रतिपादित कर्मानुष्ठान निरताः यदा फलदर्शन पर्यन्तं फलप्राप्ति पर्यन्तम् अनुष्ठाने लग्नाः भवन्ति, स्थिराः भवन्ति। अतः एव शिष्टानां लक्षणसन्दर्भे वदन्ति ते शिष्टा ब्राह्मणाज्ञेयाः श्रुतिप्रत्यक्षहेतवः। यैः श्रुतिः प्रत्यक्षीकृता तेषां ऋषीणां यत् स्मरणमस्ति, पूर्वम् अध्ययनम्, अनन्तरं विचारः, अनन्तरम् अनुष्ठानं, तदनन्तरं शिष्येभ्यः उपदेशसमये पूर्वतनस्य स्मरणं, तत्सर्वं स्मरणमेव संगृहीतं भवति, यत् स्मृतिः इति नाम्ना प्रसिद्धः। रघुवंशे वयं पठामः श्रुतिरिवार्थं स्मृतिरन्वगच्छत्। शतशः सन्ति स्मृतयः, तत्रापि मुख्या स्मृतिः मनुस्मृतिः, तदनु याज्ञवल्क्यस्मृतिः, गौतमस्मृतिः, पराशरस्मृतिः, अनन्तरम् अत्रेः, वसिष्ठस्य, शार्ङ्गधरस्य, भरद्वाजस्य सर्वेषां ऋषीणां स्मृतयः सन्ति। स्मृतिसमुच्चयः, स्मृतिचन्द्रिका इत्यादि ग्रन्थेषु स्मृतीनां पौर्वापर्यक्रमम् अपि वदन्ति प्रामाण्यविषये। यथा व्याकरणे वयं वदामः उत्तरोत्तरं प्रमाणम्, यथोत्तरं मुनीनां प्रामाण्यम् इति व्याकरणे अस्ति। धर्मशास्त्रविषये तद्विरुद्धमस्ति, पूर्वं पूर्वं प्रमाणम्। अतः एव वेदोऽखिलो धर्ममूलम्। वेदस्य प्रामाण्यं सर्वतोपरि, तदनु स्मृतीनां प्रामाण्यं, तदनु पुराणानां प्रामाण्यं। पुराणस्तरे एव आगमाः भवन्ति, स्मृतिस्तरे एव कल्पसूत्राणि भवन्ति। तदनु पुराणे एव रामायणस्य महाभारतस्यापि सङ्ग्रहः भवति। पुराणविद्या अन्या, इतिहासविद्या अन्या, एवं भारतीयानां सम्प्रदायस्य च दृष्टिः नास्ति, एका एव विद्या। तर्हि स्मृतिग्रन्थाः आहत्य एका विद्या। तदनन्तरम् अंगानि, स्पष्टतया निर्देशो नास्ति, केवलम् अंगानि इति। विद्याविषये अंगानि इत्युक्तौ वेदस्य अंगानि इति। यतोहि वेदयति इति वेदः, वेदशब्दः चतुर्भ्यः धातुभ्यः स्पष्टो भवति। विद्यते, वर्तते, एवं वेत्ति, इतोपि
विद विचारणे विद लाभे विन्दते विद लाभे विद सत्तायां विद्यते यस्य सत्ता अस्ति तस्य ज्ञानं तदनन्तरं तस्य सत्ता अस्ति तस्य विचारः विचारानन्तरं ज्ञानं ज्ञानानन्तरं लाभः नाम विद्यमानस्य सच्चिदानन्दस्य परब्रह्मणः विचारः ज्ञानं प्राप्तिः एवं सर्वमपि वेद इति शब्देन वेद इति पदेन स्पष्टं भवति वेदः एव प्रधानः ज्ञानाकरः वेदस्य विषये भगवत्पूज्यपादाः शङ्कराचार्याः शास्त्रयोनित्वात् सूत्रस्य भाष्ये वदन्ति अनेकविद्यास्थानोपबृंहितस्य प्रदीपवत् सर्वार्थावत् द्योतिनः विशेषणद्वयं वदन्ति यः प्रदीपवत् सर्वार्थावत् द्योति यश्च अनेकविद्यास्थानोपबृंहितः सः वेदः शास्त्रम् इति पदेन वेदः एव तद् विष्णुसहस्रनामस्तोत्रपाठावसरे वेदाशास्त्राणि विज्ञानम् एतत् तन्न आर्तानिषण्ण तत्र पूर्वं शास्त्रं नाम वेदः शास्त्रयोनित्वात् इत्यत्रापि शास्त्रमृग्वेदादिः इति आचार्याः वदन्ति तर्हि अनेकविद्यास्थानोपबृंहितत्वं वेदे अस्ति ताः अनेकाः विद्याः एताः एव पुराणन्यायमीमांसा धर्मशास्त्र अङ्गानि एताभिः विद्याभिः उपबृंहितः वेदः एव यथार्थप्रकाशने शक्तो भवति विद्यानाम् आश्रयं विना केवलं वेदस्य अक्षरं श्रुत्वा स्मृत्वा पठित्वा कोऽपि विचार्य अर्थं वदति तर्हि सः अल्पश्रुतः तेन तस्य हानिः धर्मस्यापि हानिः वेदस्यापि अपराधः एवं सर्वेषां कथनम् अनुभवश्च अत एव प्रसिद्धं वाक्यम् इतिहासपुराणाभ्यां वेदं समुपब्रह्मयेत् बिभेत्यल्पश्रुताद् वेदः अयं मां प्रहरिष्यति मामयं प्रहरिष्यति बिभेत्यल्पश्रुताद् वेदो मामयं प्रहरिष्यति इदम् एकमेव वचनमिति नास्ति बहूनि वचनानि एवं सन्ति यत्र बहूनां विद्यानां सम्भूय विचारेण एव धर्मनिर्णयः तत्त्वनिर्णयः कर्तव्यः तादृशी अस्ति भारतीयज्ञानपरम्परा भारतीयज्ञानपरम्परायाम् एकस्य शास्त्रस्य अभ्यासेन पारंगतः अथवा प्रमाणः इति कुत्रापि केऽपि न वदन्ति यथा उदाहरणार्थं वयं पश्यामः पतञ्जलेः पश्यतु योगशास्त्रे सः सूत्रकर्ता व्याकरणस्य भाष्यकर्ता आयुर्वेदे संहिताकर्ता भरद्वाजं पश्यतु वसिष्ठं पश्यतु कणादं पश्यतु कमपि मुनिं ऋषिं पश्यतु तेषां सर्वासु विद्यासु गतिः भवति स्म
सा एका अत्यन्तं समुचिता दृष्टिः संरक्षणीया। इदानीं सा दृष्टिः किञ्चित् शिथिला इव भाति। अहम् एकस्यैव शास्त्रस्य अध्ययनं करोमि। अस्तु, अवश्यम् उपनिषत्सु एकेन विज्ञातेन अखिलं विज्ञातम् इत्यादिकम् अस्ति, किञ्च तत्र तात्पर्यम् अन्यत्। धर्मनिर्णयार्थं, तत्त्वनिर्णयार्थं, शिष्यप्रबोधार्थं तावन्न पर्याप्तम्। अंगानि शिक्षाकल्पः व्याकरणं निरुक्तं ज्योतिषं छन्दः। अद्य प्रातः विचारः आसीत्, श्वः परश्वः अपि वयं पश्यामः। अंगैः सह एतावता अंगानि षट्, सप्तमं पुराणम्, अष्टमः न्यायः, नवमी मीमांसा, दशमं धर्मशास्त्रम्, एवं दशविद्याः। एताः दशविद्याः चतुर्भिः वेदैः सह, तेन चतुर्दशविद्याः भवन्ति। तत्र यथा वेदानां ग्रहणमस्ति तथैव उपवेदानामपि संग्रहः अत्र भवतु इति केषाञ्चन आशयः। तेन अष्टादशविद्याः इत्यपि वदन्ति। तत्रैव आगमानाम् अपि संग्रहः भवतु, तेन इतोपि विद्यानां वृद्धिः भवति। एवं विद्यानाम् अध्ययनं संस्कृतमूलमेव। संस्कृतभारती लक्ष्येषु संभाषणतः शास्त्रपर्यन्तम् अवश्यम् अत्र प्रायः भवन्तः सर्वे शास्त्रे निरताः प्रवृत्ताः। केवलम् अस्मिन् सन्दर्भे एतावदेव निवेदनं, सर्वशास्त्राणां सामान्यः वा परिचयः अवश्यं भवेत्। तेन धर्मनिर्णयः, तत्त्वनिर्णयः निर्दुष्टः, सुस्पष्टः भवति। महात्मनः तत्र तत्र यथा उत्तरे तुलसीदासाः, दक्षिणे पुरन्दरदासाः, त्यागराजाः, महाराष्ट्रे ज्ञानराजाः, ज्ञानेश्वराः, एकनाथाः, तुकारामाः, एते सर्वे सर्वाः विद्याः सम्यक् अवगत्य सारम् उक्तवन्तः, जीवनसारम्। अतः तावता साधनार्थं पर्याप्तं भवति, किञ्च ज्ञानार्थं विद्यानाम् अभ्यासः अवश्यं भवेत्। यथा उपवेदाः तथैव उपाङ्गानि इत्यपि केचन वदन्ति, किञ्च तत्र स्पष्टता नास्ति, अङ्गानि कानि उपाङ्गानि कानि इति। इदानीं दर्शनम् इति पृथक्तया पश्यन्ति। दर्शनसंकायः, दर्शनविभागः, दर्शनाध्यक्षाः, दर्शनाचार्याः एवं दृश्यते। किञ्च सा अर्वाचीना रीतिः, न तु प्राचीना।
प्रथमतया मधुसूदनसरस्वती महाभागाः सर्वदर्शनसङ्ग्रहरूप नाम्ना सर्वदर्शनसङ्ग्रह इति नाम्ना एकं ग्रन्थम् उपकृतवन्तः। किञ्च ततः पूर्वम् अधिकतया कुत्रापि दर्शनम् इति न दृश्यते। अस्तु, उपवेदेषु ऋग्वेदस्य आयुर्वेदः, यजुर्वेदस्य धनुर्वेदः, सामवेदस्य गान्धर्ववेदः, अथर्ववेदस्य अर्थशास्त्रम् अथवा स्थापत्यवेदः, एवं 4 उपवेदाः। एताः सर्वाः विद्याः पुनः केवलं मूलाभ्यासेन न पर्याप्ताः। यथा वेदस्य शिक्षादि अंगानि सन्ति, एवं पुराणमिति एका विद्या, तस्यापि कानिचन अंगानि सन्ति। मीमांसा इति एका विद्या, तस्याः अपि अंगानि सन्ति। यथा विद्यायाः अंगानि भवन्ति तथैव विद्यायाः कश्चन सारः अपि भवति। प्रत्येकस्याः विद्यायाः कश्चन संग्रहः अपि भवति। प्रत्येकस्याः विद्यायाः कश्चन रहस्यमपि भवति। रहस्य सार संग्रह अंग सहिता विद्या भवेत्। एतावता इदं कार्यम् अस्मत्कृते भविष्यत् युवकानां कृते अवशिष्टमिति वयं वक्तुं शक्नुमः। यत् प्रत्येकस्याः विद्यायाः अंगानि, तेषां विषये, अंगानां विषये, सार विषये, संग्रह विषये, रहस्य विषये संशोधनं वा, लेखनं वा, परिष्कारो वा, आविष्कारो वा भवितुमर्हति। तादृशानि कार्याणि संस्कृतभारती जनाः, संस्कृतभारती नाम संस्कृताः भारताः, संस्कृतभारती अन्य कार्यकर्ता अन्यः इति कुतः? ये अत्र आगच्छन्ति ते सर्वे संस्कृताः, तेषां मुखे भवति सा संस्कृतिः। ये अत्र आगच्छन्ति ते सर्वे भारताः, ते यत्र वसन्ति तद् भारतम्। भारतः इति देशस्य नाम अवश्यं, किञ्च वेदे प्रथमतया भारत इति संबोधनमस्ति परमेश्वरस्य। श्रेष्ठैयविष्ठ भारताग्ने द्युमन्तमाभर उदग्ने भारत द्युमत अग्ने मृणमहां असि ब्राह्मण भारत। एवं वेदे प्रथमवारं भारत इति संबोधनं यः उपास्यः पुरतः विद्यमानः चतुरस्रायतने आहवनीयाग्निः इति सः एव भारत इति। यतोहि सः सर्वेषां भरणं पोषणं प्रीणनं पालनं करोति। तदर्थमेव प्रातः उत्थाय उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येनम् इष्टापूर्ते सगुंसृजेथाम् अयञ्च, एवं सः प्रार्थयति। अस्यैव अनुवादः वयम् आगमादिषु पश्यामः। मूलं रामायणं, विश्वामित्रः कौसल्यासु प्रजा रामपूर्वा सन्ध्या प्रवर्तते, तस्य मूलं किं? वेदः उद्बुद्ध्यस्वाग्ने। सर्वं वेदात् प्रसिद्ध्यति एषः कश्चन सिद्धान्तः।
त्रीणि वाक्यानि अत्यन्तं महत्त्वपूर्णानि सन्ति, सुलभतया स्मृतौ स्थापितुं शक्यानि। सर्वं वेदात् प्रसिद्ध्यति प्रथमवाक्यं, वेदाः सर्वहितार्थाय इति द्वितीयं वाक्यं, वेदे सर्वं प्रतिष्ठितम्। अस्माकं बुद्धेः स्थैर्यार्थं ततश्च अस्माकं यः अभ्यासः, यः श्रमः, यत् संशोधनं तत् कस्यां दिशि कियत्पर्यन्तं भवेत्, तर्हि वेदे किं कथितमस्ति तद् मया ज्ञातं वा अनुभूतं वा तावत्पर्यन्तं मम दृष्टिः पतिता वा। इदानीं शनैः शनैः पाश्चात्यं नूतनं विज्ञानं वेदसमीपं गच्छदस्ति। दूरतः आरब्धं, यतोहि वेदः दूरीकृतः, अतः सत्यात् दूरे गताः। अन्वेषणे सत्यस्यैव अन्वेषणं भवति, सत्यान्वेषणे शनैः शनैः यः कश्चित् यस्मिन् कस्मिन्नपि मार्गे गच्छति, अवश्यं सः वेदं जानादेव, वेदपर्यन्तं गच्छेदेव, तावत्पर्यन्तं विरामः न। यतोहि वेदे सर्वं प्रतिष्ठितं, सर्वं वेदात् प्रसिद्ध्यति। समयः समाप्तः वा? अस्तु, तर्हि अत्यन्तं संक्षेपेण यथामति चतुर्दशविद्याः तद्विषये केवलं प्रस्तावः एव, सर्वेषां नामानि अपि न कथितानि। यदि तद्विषयकग्रन्थानां नामानि अपि यदि पठामः तर्हि तेनापि महान् लाभः भवेत्। पठनाय ओहो इदम् अवशिष्टम्, इदम् अवशिष्टम्, इदम् अवशिष्टं। बहवः पृच्छन्ति मया इतोपि किं पठनीयं, किमपि पुस्तकं सूचयन्तु, कामपि विद्यां सूचयन्तु। तर्हि प्रस्थानभेदः इति मधुसूदनसरस्वतीनां ग्रन्थः अत्यन्तं लघुः ग्रन्थः, किञ्च द्रष्टव्यः, ततः वयं ज्ञातुं शक्नुमः। तथा भवतु इति सर्वेभ्यः प्रणामपूर्वकं धन्यवादान् उक्त्वा ओम स्वस्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ओम तत्सत्। जयतु भारतं, जयतु संस्कृतम्।